मुखंगिरस्य तौ बाहुरूपादाच्यते ब्रह्ममस्तु पारे सर्वाणि रूपाणि विद्यधीरः नामानि कृत्वा विपदञ्जनास्ते दाता पुरस्ताद्यमुदानहार शक्रः प्रविद्वान् प्रतिशश्चरस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमेदन्तदेवाः तानि कर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य समाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रेतब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे।